ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ महालक्ष्मी महालक्ष्मीदेवये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ देविये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ऊ महालक्ष्मी देविये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ महालक्ष्मी देविये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ देविये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ऊ लक्ष्मीदेवी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं ॐ महालक्ष्मीदेवी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ देविये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ महालक्ष्मी देविये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं ॐ महालक्ष्मी देविये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं ॐ महालक्ष्मीदेवये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ देविये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्री लक्ष्मीदेवी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ महालक्ष्मीदेव नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ महालक्ष्मीदेव्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ऊ लक्ष्मीदेवी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ महालक्ष्मीदेव नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ देविये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ऊ लक्ष्मीदेवी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मीदेवये नमः ॐ श्री श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ देविये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं लक्ष्मीदेवये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मीदेव नमः ॐ श्री श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं ॐ देविये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ देविये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ महालक्ष्मी देविये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं ॐ महालक्ष्मी देविये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ देविये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ महालक्ष्मीदेव नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मीदेवयै नमः ॐ श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ महालक्ष्मी महालक्ष्मीदेव्यै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ महालक्ष्मी महालक्ष्मीदेवी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं ॐ महालक्ष्मी महालक्ष्मीदेवयै नमः ॐ श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ देविये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ देविये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ देविये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्री लक्ष्मीदेवी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ महालक्ष्मीदेव नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ महालक्ष्मीदेवये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्री लक्ष्मीदेवी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ महालक्ष्मीदेव नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ देविये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मीदेवये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मीदेव नमः ॐ श्री श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ देविये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं लक्ष्मीदेवयै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं ॐ महालक्ष्मीदेवी नमः ॐ श्री श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ महालक्ष्मी महालक्ष्मीदेवये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं लक्ष्मीदेवयै नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ महालक्ष्मीदेव नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्रीं ॐ देविये नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदप्रसीदा श्रीं ह्रीं श्री लक्ष्मीदेवी नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं ॐ महालक्ष्मीदेव नमः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं ॐ देविये नमः